श्रीगुरुभ्यो नमः। श्रूयते खलु? आं श्रूयते। अद्यतनकक्ष्यां प्रति सर्वेभ्यः स्वागतं। मङ्गलं कुर्मः। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। अस्तु, तर्हि आरम्भं कुर्मः। ह्यः किं जातमिति स्मरन्ति वा? ह्यः यदस्माभिः पठितं तत्र प्रश्नाः सन्ति चेत् भवितुमर्हन्ति। सन्ति वा प्रश्नाः? अस्तु, तर्हि अग्रे गच्छामः। किं पठितं ह्यः अस्माभिः इत्युक्तौ तत्र व्याकरणशब्देन शब्दः उच्यते वा सूत्रमुच्यते वा इति चेत् उभयं न, लक्ष्यलक्षणसमुदितम् इत्युक्तौ शब्दसूत्रसहितः समुदायः यः वर्तते सः शब्दशब्देन उच्यते इति एकः पक्षः समीचीनः। अपरः सूत्रम् इति यः पक्षः आसीत् इत्युक्तौ व्याकरणशब्देन सूत्रम् उच्यते इति पक्षः अपि समीचीनः इति साधितं। तत्र सूत्रपक्षे पूर्वं ये दोषाः प्रतिपादिताः आसन् षष्ठ्यर्थः नोपपद्यते, शब्दाप्रतिपत्तिः इति ते दोषाः वारिताः। तद् अन्ततो गत्वा सिद्धान्तः कः इत्युक्तौ व्याकरणशब्देन सूत्रशब्दसमुदितः समुदायः वक्तुं शक्यते, एवं केवलं सूत्रमपि व्याकरणशब्देन वक्तुं शक्यते इति सिद्धान्तितं। तदुत्तरं भाष्यकारैराक्षेपः कृतः वर्णानाम् अथ किमर्थः वर्णानाम् उपदेशः इति आरब्धमासीत्। वर्णानाम् उपदेशः कुतः कृतः? यतः व्याकरणं कुतः प्रवृत्तम् इत्युक्तौ साधुशब्दानाम् अनुशासनार्थं व्याकरणम् आरब्धं। व्याकरणस्य उपदेशः कुतः आरब्धः इति चेत् साधुशब्दानाम् अन्वाख्यानार्थं। शब्दानाम् अन्वाख्यानार्थं वर्णानाम् उपदेशः कुतः कृतः इति आक्षेपः कृतः। तदेव पठामि। आचार्य, स्क्रीन् शेरिंग कर्तुं शक्यते वा? करोमि। अथ किमर्थः वर्णानाम् उपदेशः इति। न हि वर्णोपदेशेन कस्यचित् शब्दस्य अनुशासनमिति भावः। वर्णानाम् उपदेशेन शब्दानाम् अनुशासनं तु न भवति। शब्दानुशासनं स्यादित्येतदर्थं व्याकरणम् आरब्धं। तर्हि वर्णानाम् उपदेशः कुतः कृतः इति आक्षेपः कृतः। स्पष्टं वा? आम्। तत्प्रति उत्तरम् उच्यमानं ह्यः अस्माभिः चर्चितं। तत्र लाघवेन विषयाणां ज्ञानं भवतु, अपि च प्रत्याहारसाधनार्थं वर्णानाम् उपदेशः कृतः इति भवतीभिरेव उक्तं। सः एव विचारः अत्र भाष्यकारैरपि उच्यते। वृत्तिसमवायार्थः उपदेशः इति। वृत्तिसमवायार्थं वर्णानाम् उपदेशः कृतः इति अत्र वदन्तः सन्ति भाष्यकाराः। तत्र वृत्तिसमवायः नाम कः इत्युक्तौ वृत्तये समवायः वृत्तिसमवायः। तत्र समवायः इत्यस्य सन्निवेशः इत्यर्थः। क्रमेण उपदेशः इति। वृत्तिसमवायार्थः क्रमेण उपदेशार्थं वर्णानाम् उपदेशः कृतः इत्युक्तौ वृत्तये समवायः वृत्तिसमवायः।
वृत्तये इत्युक्तौ लाघवेन शास्त्रे प्रवृत्त्यर्थं वर्णानाम् उपदेशः कृतः। व्याकरणशास्त्रे लाघवेन व्याकरणशास्त्रस्य अधिगमनार्थम् अवगमनार्थं वर्णानाम् उपदेशः कृतः इत्यर्थः। कथम् इति चेत् तत्र वृत्तिसमवायार्थः इत्यत्र त्रिधा समासः उच्यते। वृत्तये समवायः वृत्तिसमवायः, वृत्त्यर्थः वा समवायः वृत्तिसमवायः, वृत्तिप्रयोजनो वा समवायः वृत्तिसमवायः इति। पूर्वम् एवं समासः कुत्र दृष्टः अस्माभिः इति स्मरन्ति वा? पूर्वम् एवम् एकः शब्दः आगतः आसीत्, धर्मनियमः। सम्यक् भगिनी, धर्माय नियमः धर्मनियमः इत्यत्र अस्माभिः पठितमासीत्। तद्वत् अत्रापि त्रिधा समासः उच्यते। धर्माय नियमः इत्यादिषु यथा समासः दर्शितः आसीत् तद्वत् अत्र समासं दर्शयन्ति। वृत्तये समवायः वृत्तिसमवायः, वृत्त्यर्थः वा समवायः वृत्तिसमवायः, वृत्तिप्रयोजनो वा समवायः वृत्तिसमवायः इति। आचार्य, अहं करोमि वा, भवन्तः कुर्वन्ति वा? हरि ओम् आचार्य। श्रूयते वा? इदानीं श्रूयते। हरि ओम्। हा, अन्याभ्यः श्रूयते खलु भगिनी, भगिन्या? आमाम्। आचार्य, स्क्रीन् शेरिङ्ग् कुर्वन्ति वा? इदानीं दृश्यते? नास्ति। दृश्यते वा? न आरब्धम् इतोपि। नैव आरब्धम्। भवतां लोगो केवलं दृश्यमानम्। इदानीं दृश्यते। तत्र पश्यन्तु, वृत्त्यर्थः वृत्तिसमवायार्थः उपदेशः। सर्वाः पश्यन्त्यः सन् इत्युक्तौ दृश्यते खलु सर्वेभ्यः स्क्रीन्? आम्। वृत्तिसमवायार्थः वर्णानाम् उपदेशः कृतः इति। तत्र त्रिधा समासः उच्यते इति मया उक्तं। वृत्तये समवायः वृत्तिसमवायः, वृत्त्यर्थः वा समवायः वृत्तिसमवायः, वृत्तिप्रयोजनो वा समवायः वृत्तिसमवायः इति। तत्र प्रथमसमासेन किम् अभीप्सितं, किं प्राप्यते इति चेत् लाघवेन शास्त्रे प्रवृत्त्यर्थं वर्णानाम् उपदेशः क्रियते इति। तेन किं सिद्ध्यति? लाघवेन शास्त्रप्रवृत्तिः कथं भवति इति चेत् वर्णानाम् उपदेशे सति संज्ञाः सिद्धाः भवन्ति। अण् उण् इत्यादयः संज्ञाः सिद्धाः भवन्ति इति कृत्वा तैः इको यणचि इत्यादि शास्त्राणां सिद्धिर्भवति। इको यण् इकः यण् अचि इति यदि एवं अणादि संज्ञानां साधनं वर्णानाम् उपदेशेन न स्यात् तर्हि किं वक्तव्यमासीत् पाणिनिना इति चेत् अ इ उ ऋ लृ इत्येतेषां स्थाने य व र ल इत्येते आदेशाः भवन्ति इति गौरवेण किञ्चित् प्रतिपादनीयं स्यात् आचार्यैः। अतः तन्न अभीप्सितमत्र। इत्युक्तौ लाघवेन शास्त्रे प्रवृत्तिः इष्टः, अतः लाघवेन शास्त्रे प्रवृत्त्यर्थं वृत्तिसमवायार्थं वर्णानाम् उपदेशः कृतः इति। द्वितीयः वृत्त्यर्थः वा समवायः वृत्तिसमवायः इत्युक्तौ क्रमेण
एकस्य स्थाने इदानीम् एकः स्थाने यण्वर्णानाम् आदेशः भवति इत्युक्तौ तत्र यथासङ्ख्यम् आदेशः विधीयते। इ स्थाने यकारः, उकारस्य स्थाने वकारः इत्येवं यथासङ्ख्यम् आदेशः स्यात् इत्येतदर्थं वृत्तयः इत्युक्तौ क्रमेण शास्त्रे प्रवृत्त्यर्थम् इत्युक्तौ इ उ ऋ लृ इत्येतेषां वर्णानां स्थाने क्रमेण य व र ल इत्येतेषां सन्निवेशः यथा स्यात् यथासङ्ख्यं शास्त्रस्य प्रवृत्तिः भवतु इत्येतदर्थं वर्णानाम् उपदेशः कृतः। एवं वर्णाः उपदिष्टाः इत्यस्मात् कारणादेव क्रमेण शास्त्रे प्रवृत्तिर्भवति इत्यर्थः। एवं वृत्तिप्रयोजनार्थं वा वर्णानाम् उपदेशः कृतः। वृत्तिप्रयोजनो वा वर्णानाम् उपदेशः इति। कथं वृत्तिप्रयोजनं भवति इत्युक्तौ वर्णानाम् उपदेशानन्तरम् अण् इत्यादि प्रत्याहाराः सिद्ध्यन्ति। अणादिप्रत्याहार साधनानन्तरं ढ्रलोपे पूर्वस्य दीर्घोणः इत्यादि शास्त्रेषु अस्माकं प्रवृत्तिर्भवति। अण् इति प्रत्याहारस्य ज्ञानानन्तरमेव तादृशशास्त्रे प्रवृत्तिः दृश्यते इत्येतदर्थं वर्णानाम् उपदेशः कृतः इत्यर्थः। स्पष्टं वा? अन्तिम यदस्ति तद् न पूर्णतया स्पष्टं भगिनि। अन्तिमं प्रयोजनं वृत्तिप्रयोजनो वा वृत्त्यर्थः इति वा? वृत्तिप्रयोजनो वा समवायः वृत्तिसमवायः इति नावगतं वा? ढ्रलोपे पूर्वस्य दीर्घोणः तस्य अस्य सम्बन्धः कः? सम्यक्। इदानीं पश्यतु, सूत्रं वर्तते। सूत्रे यदि वयं प्रत्येकं पदं सम्यक् जानीमः तर्हि तावदेव खलु सूत्रस्य समग्रस्य अर्थः ज्ञायते। तत्र इदानीं ढ्रलोपे पूर्वस्य दीर्घः अणः इति पदं वर्तते। तत्र यदि अणुपदज्ञानम् अपेक्षितं तर्हि प्रत्याहाराणां ज्ञानम् अपेक्षितं खलु। प्रत्याहाराणां ज्ञानम् अपेक्षितम् इत्युक्तौ वर्णानाम् उपदेशः कर्तव्यः एव। तस्मात् अण् इत्यादि प्रत्याहाराणां सम्यक् ज्ञानानन्तरं वृत्तिप्रयोजनं भवति इत्युक्तौ शास्त्रे प्रवृत्तिर्भवति। ढ्रलोपे पूर्वस्य दीर्घोणः इति शास्त्रे प्रवृत्तिः अण् इति पदार्थज्ञानानन्तरमेव भविष्यति खलु। तस्मात् वर्णानाम् उपदेशः कर्तव्यः इत्यर्थः। स्पष्टं वा? तत्र इदानीं तदेव उक्तं वृत्तिसमवायार्थः वर्णानाम् उपदेशः कर्तव्यः इति। किमिदं वृत्तिसमवायार्थः इति? वृत्तये समवायः वृत्तिसमवायः, वृत्त्यर्थो वा समवायः वृत्तिसमवायः, वृत्तिप्रयोजनो वा समवायः वृत्तिप्रयोजनः वृत्तिसमवायः इति त्रिधा समासः प्रदर्शितः। अवगतं वा? का नाम वृत्तिः? का पुनः वृत्तिः इति चेत् शास्त्रप्रवृत्तिः, शास्त्रे प्रवृत्तिः वृत्तिः इत्यर्थः। अथ कः समवायः? समवायशब्दस्य कः अर्थः इति चेत् वर्णानाम् आनुपूर्व्येण सन्निवेशः। इदानीं पश्यन्तु, आनुपूर्वी कथम् अत्र वर्तते इति चेत् अ इ उण् सामान्यतया वयं कथं पठामः आदौ इति चेत् अ इ इत्येवं वर्णाः दृष्टाः अस्माभिः पूर्वं। परन्तु अत्र शास्त्रे कथं वर्णाः उपदिष्टाः इत्युक्तौ अ इ उण् यथा वयं पठामः तद्वद् वर्णानाम् उपदेशः नास्ति। अ इ उण् ऋ लृक् इत्येवं वर्णानाम् आनुपूर्व्येण सन्निवेशः वर्तते। एवम् ईदृश आनुपूर्वी सन्निवेशः वर्तते चेदेव यदभीप्सित अस्माभिः इत्युक्तौ ये प्रत्याहाराः अभीप्सिताः
ते प्रत्याहाराः एवम् आनुपूर्वी सहित निर्देशः क्रियते चेदेव प्राप्तुं शक्नुमः, अन्यथा नैव प्राप्तुं शक्यते इत्यस्मात् ईदृश आनुपूर्व्येण सन्निवेशः वर्तते चेदेव यदभीप्सितं प्रयोजनं तत् प्राप्तुं शक्नुमः इति। तदेव उक्तम्। अथ कः समवायः इत्युक्तौ वर्णानाम् आनुपूर्व्येण सन्निवेशः समवायः इति। तर्हि उपदेशः नाम कः इत्युक्तौ उपदेशशब्दस्य उच्चारणम् इत्यर्थः। उपदेशशब्दात् उच्चारणम् इत्यर्थः कथं प्राप्यते इति चेत् उप इति तत्र उपसर्गः, दिश इति तत्र उपदेशः इत्यत्र दिश उच्चारणे इति धातुः। दिश उच्चारणे इति धातुः इति कृत्वा उपदेशशब्दस्य उच्चारणम् इत्यर्थः। तदेव उक्तम्। अथ कः उपदेशः? उच्चारणं। कुत एतत्? कथमयमर्थः प्राप्तः इति चेत् दिश उच्चारणक्रियः, दिशिः उच्चारणक्रियः। दिशि धातोः कः अर्थः इत्युक्तौ उच्चारणम् इत्यर्थः। तत्र आचार्येण गौः इति उच्चारणं कृतम्। आचार्यैः गौः इति उच्चारणं कृतम् इत्युक्तौ शिष्यः कथं गृह्णाति इत्युक्तौ आचार्येण गौः इति शब्दः उपदिष्टः इति शिष्यः गृह्णाति। तस्मात् उपदेशः इत्यस्य कः अर्थः इत्युक्तौ उच्चारणम् इत्यर्थः। तदेव उक्तम्। आचार्यः हि वर्णान् आह इत्युक्तौ वर्णान् उच्चारयति, ते एव वर्णाः उपदिष्टाः इति अस्माभिः प्रयुज्यन्ते। तदेव उक्तम्। उपदिष्टाः इमे वर्णाः इति। आचार्येण ये वर्णाः उच्चारिताः ते वर्णाः उपदिष्टाः इत्यर्थः। ते एव वर्णाः, ते इमे वर्णाः उपदिष्टाः इति अस्माभिः व्यवह्रियते। आचार्याणाम् उच्चारणमेव उपदेशः इत्यर्थः। स्पष्टं वा? हरि ओम्। तदेव एकवारं समग्रं पठामि। वृत्तिसमवायार्थः वा वृत्तिसमवायार्थः वर्णानाम् उपदेशः कर्तव्यः। किमिदं वृत्तिसमवायार्थः इति? वृत्तये समवायः वृत्तिसमवायः, वृत्त्यर्थो वा समवायः वृत्तिसमवायः, वृत्तिप्रयोजनो वा समवायः वृत्तिसमवायः। का पुनर्वृत्तिः? शास्त्रप्रवृत्तिः। अथ कः समवायः? वर्णानाम् आनुपूर्व्येण सन्निवेशः समवायः। अथ कः उपदेशः? उच्चारणं। कुत एतत्? दिशिरुच्चारणक्रियः। आचार्यः हि वर्णानाः उपदिष्टाः इमे वर्णाः इति। प्रदीपकाराः तत्र सम्पूर्णं समासस्य कथं कः अर्थः इति पुनः स्पष्टं वदन्ति। वृत्तिसमवायार्थः इति लाघवेन शास्त्रप्रवृत्त्यर्थम् इत्यर्थः। लाघवेन शास्त्रे प्रवृत्त्यर्थम् इति वृत्तिसमवायार्थः इत्यस्य लाघवेन शास्त्रे प्रवृत्त्यर्थम् इत्यर्थः। धर्मनियमवत् समासः। यथा भगिन्या भवत्या पूर्वं स्मृतम् अग्रे किञ्चित्। प्रदीपः आचार्य अग्रे। आचार्य अस्तु, तत्र प्रदीपे अग्रे वर्तते धर्मनियमवत् समासः इति। वृत्त्यर्थ इति शास्त्रप्रवृत्तिप्रत्यासन्नत्वं समवायस्य दर्शयति इत्युक्तौ प्रवृत्तिः कथं भवति? इदानीं वृत्तिसमवायः इत्यस्य शास्त्रे प्रवृत्त्यर्थः इत्युक्तं खलु, प्रवृत्तिः इत्यर्थः इत्युक्तं। तर्हि शास्त्रप्रवृत्तिः कथम् इति इदानीं दर्शयन् अस्ति। इज्ञणः इत्यादौ हि यथासङ्ख्यं शास्त्रं वर्णसन्निवेशमात्रादेव
वर्णसन्निवेशमात्रादेव अवतिष्ठते। एवं वर्णानाम् उपदेशः क्रियते चेदेव यथासङ्ख्यं शास्त्रे यथासङ्ख्याद्यादेशाः भवितुमर्हन्ति इति कृत्वा एवं शास्त्रे प्रवृत्त्यर्थम् इत्यर्थः वृत्तिसमवायः इत्यस्य। प्रयोजन इति पारम्पर्येण शास्त्रे प्रवृत्तौ अस्य अङ्गत्वम्। अस्य इत्युक्तौ वर्णानाम् उपदेशस्य पारम्पर्येण शास्त्रे प्रवृत्तौ अङ्गत्वं वर्तते। तच्च कथम् इति चेत् सतिः समवाये वर्णानाम् उपदेशे एव इत्संज्ञादिकं सिद्ध्यति। इत्संज्ञादिकं सिद्ध्यति चेत् ततः आदिरन्त्येन सहेत इत्यादिभिः प्रत्याहाराः सिद्ध्यन्ति। प्रत्याहारसाधनार्थं ततः ढ्रलोपे इत्यादि शास्त्रप्रवृत्तिः इति। तदेव उक्तं सतिः समवाये इत्संज्ञा ततः आदिरन्त्येन इति ततः ढ्रलोपे इत्यादि शास्त्रप्रवृत्तिः। अवगतं? प्रदीपः अवगतो वा? एवं वृत्तिसमवायार्थः वर्णानाम् उपदेशः कर्तव्यः इति। इतः परं प्रयोजनान्तरम् उच्यते। एकं वृत्तिसमवायार्थः वर्णानाम् उपदेशः इति प्रथमं प्रयोजनं। द्वितीयं प्रयोजनं किम् इत्युक्तौ अनुबन्धकरणार्थश्च इति। अनुसृत्य बध्यन्ते इति अनुबन्धाः। ते तादृश अनुबन्धाः भवेयुः इत्येतदर्थं वर्णानाम् उपदेशः कृतः। तादृश अनुबन्धैः किं साधयितुं शक्यते इति चेत् प्रत्याहाराः साधयितुं शक्यन्ते। प्रत्याहारसाधनार्थं लाघवेन शास्त्रे प्रवृत्तिर्भविष्यति इति। एवं अनुबन्धकरणार्थं वर्णानाम् उपदेशः कर्तव्यः। अनुबन्धाः कृतः इत्यस्मादेव शास्त्रे प्रवृत्तिर्भवति। इत्युक्तौ वृत्तौ समावेशः भवति। एवं वृत्तिसमवायार्थः अपि च अनुबन्धकरणार्थश्च वर्णानाम् उपदेशः कर्तव्यः इति। अनुबन्धकरणार्थश्च वर्णानाम् उपदेशः अनुबन्धान् आसङ्क्ष्यामि इति। न हि अनुपदिश्य वर्णानुबन्धाः शक्या आसङ्क्तुम्। इत्युक्तौ वर्णानाम् उपदेशं विना अनुबन्धाः कर्तुं न शक्यन्ते। इत्युक्तौ अनुबन्धानाम् उपदेशः वर्णानाम् उपदेशं विना भवितुं नार्हति इति कृत्वा अनुबन्धकरणार्थं वर्णानाम् उपदेशः कृतः इत्यर्थः। अवगतम्? हरि ओम्। अवगतम्? आमाम्। स एषः वर्णानाम् उपदेशः वृत्तिसमवायार्थश्च अनुबन्धकरणार्थश्च एवं अनुबन्धकरणार्थं वृत्तिसमवायार्थञ्च वर्णानाम् उपदेशः कृतः। तेन किं सिद्धं भवति इत्युक्तौ वृत्तिसमवायश्च अनुबन्धकरणञ्च प्रत्याहारार्थम्। प्रत्याहारः वृत्त्यर्थः। एवं प्रत्याहारकरणार्थमेव वर्णानाम् उपदेशः कृतः। वृत्तिसमवायार्थञ्च अनुबन्धकरणार्थञ्च वर्णानाम् उपदेशः कृतः। तादृशवर्णानाम् उपदेशेन किं सिद्ध्यति इत्युक्तौ प्रत्याहारः सिद्ध्यति। एवं प्रत्याहारकरणार्थं वर्णानाम् उपदेशः कर्तव्यः इति अन्ततो गत्वा प्राप्यते। प्रत्याहारार्थमिति प्रत्याहारशब्देन अनादिकाः संज्ञाः उच्यन्ते इत्यर्थः। उच्यन्ते इति प्रदीपकारः। अवगतम्? अग्रे इतोप्येकं प्रयोजनान्तरम् उच्यते इष्टबुद्ध्यर्थश्च वर्णानाम् उपदेशः इति। यदभीप्सितं
यः अभीप्सितः शब्दः इत्युक्तौ अभीप्सितः शब्दः कः इत्युक्तौ साधुशब्दः साधुशब्दान् पठामः इत्येतदर्थं वर्णानाम् उपदेशः कृतः इति यदि वर्णाः एव दुष्टाः उपदिष्टाः स्युः तर्हि दुष्टैः वर्णैः दुष्टानामेव शब्दानां प्रतिपत्तिर्भवति साधुशब्दानां प्रतिपत्तिः न भवति तस्मात् इष्टबुद्ध्यर्थश्च वर्णानाम् उपदेशः कृतः इष्टबुद्धिः कः इत्युक्तौ साधुशब्दानां प्राप्तिः इष्टबुद्धिः तादृशान् साधुशब्दान् जानीमः इत्येतदर्थं वर्णानाम् उपदेशः कृतः इष्टान् वर्णान् बोध्यामहे इति इत्युक्तौ यदि इष्टाः वर्णाः इत्युक्तौ समीचीनाः वर्णाः यदि समीचीनाः इत्युक्तौ कलादिदोषरहिताः वर्णाः एव उपदिष्टाः यतः कलादिदोषरहिताः वर्णाः यदि उपदिश्यन्ते तर्हि तादृशदोषरहितैः वर्णैः एव साधुशब्दानां प्रतिपत्तिर्भवति इति कृत्वा इष्टान् वर्णान् बोध्यामहे इत्येतदर्थं वर्णानाम् उपदेशः कृतः इति बोध्यामहे इत्युक्तौ इष्टान् वर्णान् कलादिदोषरहितान् वर्णान् वक्तुम् इष्यामहे इच्छामः वयम् इत्येतदर्थं वर्णानाम् उपदेशः कृतः इति इष्टान् वर्णान् बोध्यामहे इति न हि अनुपदिश्य वर्णान् इष्टाः वर्णाः शक्याः विज्ञातुम् यदि वर्णानाम् उपदेशः नैव कृतः स्यात् तर्हि इष्टाः वर्णाः के इति ज्ञातुं न शक्यते तस्मात् वर्णानाम् उपदेशः कृतः इति इष्टबुद्ध्यर्थश्च इति सतिः उपदेशे कलादिदोषरहिताः ये वर्णाः निर्दिष्टाः ते तथैव प्रयोक्तव्याः इत्युक्तं भवति वर्णानां कलादिदोषरहितानां वर्णानाम् उपदेशेनैव एते एव वर्णाः उपदेष्टव्याः एते वर्णाः एव प्रयोक्तव्याः इति ज्ञानम् अस्माकं भवति इत्यस्मात् वर्णानाम् उपदेशः कर्तव्यः इत्युक्तं स्पष्टं वा महोदय कलादि कलादिः इत्युक्तौ दोषसहिताः वर्णाः दुष्टाः वर्णाः इत्यर्थः साधुवर्णः न दुष्टः वर्णः दोषसहितः वर्णः कलादिः इति कश्चन दोषः तादृशाः वर्णाः इदानीं यः समीचीनः इति कदा अवगम्यते इत्युक्तौ दोषसहितः नास्ति अयम् इत्यवगम्यते चेदेव उपदेशः क्रियते चेदेव खलु अयमेव समीचीनः इत्यवगम्यते अन्यथा नावगम्यते इत्यस्मात् उपदेशः कृतः एते एव समीचीनाः वर्णाः नान्ये इति ज्ञानार्थं कृतम् इत्यर्थः अवगतं वा एतदग्रे पुनः आक्षेपः क्रियते कः इत्युक्तौ तत्र अस्माकम् उदात्त अनुदात्त स्वरितसहिताः वर्णाः अपि अस्माभिः इष्यन्ते ते अपि साधवः खलु वर्णाः उदात्तः अकारः अनुदात्तः अकारः स्वरितः अकारः यः वर्तते सो केवलम् अकारः न अन्येषु अपि अज्वर्णेषु उदात्तानुदात्तस्वरितसहिताः वर्णाः अपि साधवः इति अस्माभिः गृह्यन्ते ते अपि साधवः एव खलु शास्त्रेऽस्मिन् तर्हि तेषाम् उपदेशः न कृतः तत्र अ इ उन् ऋ लिक् इत्यत्र स्वरसहितानां वर्णानाम् उपदेशः नास्ति तर्हि तेषाम् उपदेशः नास्ति इत्यस्मात् ते किम् असाधवः वा शब्दाः न खलु ते अत्र न उपदिष्टाः ते तर्हि दोषसहिताः वर्णाः वा तेषाम् उपदेशः नास्ति इत्यस्मात् प्रयोगः कथं तेषाम् इति अग्रे आक्षेपः क्रियते ततः अग्रे पश्यामः आक्षेपः कः इत्यवगतो वा ततः यः आक्षेपः श्रुतः ततः श्वः पश्यामः
इतोपि एकवारम् आक्षेपम् उक्त्वा पङ्क्तिसमन्वयं श्वः करोमि। अद्यत्र समापयामः। तत्कर्म मङ्गलं वदामः। अत्र प्रश्नाः सन्ति वा? अद्य यदस्माभिः पठितं तत्र प्रश्नाः सन्ति वा? अत्र प्रश्नः तु न वदामि, किञ्चित् चिन्तनं मनसि आयाति अत्र। महोदय वदन्तु। अत्र किं निर्णीतमिति चेत् शास्त्रप्रवृत्त्यर्थं वर्णसमवायः अपेक्ष्यते। वर्णानाम् उपदेशः शास्त्रप्रवृत्त्यर्थः इति सम्यक्। अस्तु, तर्हि वर्णसमवायः कः चेत् तत्र वर्णानाम् आनुपूर्वेण सन्निवेशः नाम सत्यं। तत्र शिवसूत्रेषु येन क्रमेण आयोजिताः तया रीत्या एव अपेक्ष्यते। सत्यं, सः एव क्रमः अपेक्षितः। तादृशक्रमेण आनुपूर्वी सहितनिर्देशेन एव शास्त्रे प्रवृत्तिर्भवति। अन्यथा अण् इत्यादि प्रत्याहाराः न सिद्ध्यन्ति खलु। यः क्रमः अस्माभिः इदानीं भाषायां प्रयुज्यते खलु, अ आ इ ई उ ऊ इत्येवं क्रमः अपि वर्तते। सः क्रमः अत्र आचार्येण न आदृतः, यतः इयम् आनुपूर्वी भवति चेदेव शास्त्रे प्रवृत्तिर्भवति, अन्यथा न भवति खलु। सत्यं। चिन्तनम् इदमस्ति, इदानीन्तनकाले आधुनिककाले वयं किम् अ इ ई उ अनया क्रमेण पठामः। तस्मिन् काले भगवतः पतञ्जलेः काले तस्मिन् ते पठन्ति इति तथा तु न, परन्तु शिवसूत्रेषु येन क्रमेण उपदिष्टाः तस्मिन् क्रमे अपि न अध्ययनं न प्रचलितमिति चिन्तनं कर्तुं शक्नुमः। भिन्नक्रमेण अध्ययनं वर्णानाम् अध्ययनं प्रचलति इति कृत्वा अत्र भ्रमः भवितुम् अर्हति। अतः शिवसूत्रक्रमेण एव वर्णसमवायः भवेत्। अतः तत्र उक्तं, पश्यन्तु, आनुपूर्वी सहितः निर्देशः इति। आनुपूर्वी इत्युक्तौ इयमेव आनुपूर्वी स्यादिति। अत्र शास्त्रे या आनुपूर्वी प्रदर्शिता सा एव आनुपूर्वी स्यादित्यर्थः। इत्युक्तौ भवतां प्रश्नः कः इति मया एवं गृहीतं, लोके यः क्रमः आदृतः वर्तते तस्य अपि च अस्य भ्रमः, अनयोर्मध्ये भ्रमः स्यादिति खलु। तत्र प्रश्नः तु न वदामि, तत्र तदानीन्तनकाले अपि भिन्नक्रमेण अध्ययनम् आसीत्। शास्त्र प्रवृत्त्यर्थं भिन्नक्रम अपेक्ष्यते, तत् स्पष्टतार्थम् अत्र निर्देशः। एवं सम्यक्। अपि च उपदेशः इत्युक्तं खलु, आचार्यस्य उपदेशक्रमः कः इत्युक्तौ अयमेव क्रमः। सत्यं स्पष्टम्। अस्तु, अन्ये प्रश्नाः? अस्तु, तर्हि समापयामः। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। सर्वेभ्यः धन्यवादाः।